हरि ओम सर्वे जनाः सुखिनो भवन्तु. I shall give a new talk on physics in Sanskrit grammar, in Sanskrit language. Just before I have given in English language and Tamil. अतः संस्कृतभाषायां संस्कृतभाषामुखेन एव एतत् प्रसङ्गम् अहं करोमि. बौद्धशास्त्रम् अस्माकं संस्कृतव्याकरणेषु विद्यते इति अहं किञ्चित् संशोधनं कृत्वा परिशीलनमपि कृत्वा मम अभिप्रायः अहम् इदानीं वदामि. पश्यतु, भूतकालः इति सर्वासां भाषाणां विद्यन्ते. सर्वासां भाषाणां नियमः व्याकरणमेव. व्याकरणमुखेन भूतकालं वा वर्तमानकालं वा अथवा भविष्यकालं वा पास्ट प्रेजेंट एंड फ्यूचर इति वर्तन्ते. तत्र प्रत्येकतया यदि वयं पश्यामः चेत् व्याकरण विषये कश्चन आश्चर्यः परिणामं मिलति. अहमपि विस्मयामि तत् दृष्ट्वा. अहं वदामि, सामान्य साधारण रीत्या द्विविध भूतकालः स्तः. उत्तम भूतकालः, उत्तम प्योर परफेक्ट पास्ट टेंस, संपूर्ण भूतकालः अथवा अपूर्ण भूतकालः, इम्पर्फेक्ट पास्ट टेंस इति वदति. उदाहरणं ददामि. इम्पर्फेक्ट इति अहं कश्चन कार्यं कुर्वन् आसम्. पास्ट टेंस, I was doing. अहं कार्यम् अकरवम् इति इम्पर्फेक्ट. परफेक्ट इति अकार्षम्. आङ्ग्लभाषायां परफेक्ट इति I did. तावदेव. अतः पश्यन्तु, संस्कृतभाषायां विशेषतया आश्चर्यरूपेण तृतीय भूतकालः अस्ति. तस्य नाम लिट्लकारः इति. सामान्य भूतकालः, उत्तम भूतकालः इति विषये रूपः तस्य नाम संस्कृतभाषायाम् इति लङ्लकारः इति वदति. लुङ्लकारः इति वदति. लङ्लकारः इति अपूर्णभूतकालः, नाट् अ परफेक्ट पास्ट टेंस. I was doing इति. अहम् एकं कार्यं कुर्वन् आसम्. आसम् इस् अहम् पास्ट टेंस. अतः समीचीनमेव. परन्तु संस्कृतभाषायां प्राचीनकालविषयान् यदि वयं निर्दिष्टामः चेत्, उल्लेखनं करणीया चेत्, एतादृश लिट्लकाररूपाणि अस्माभिः प्रयोजनीया. एतत् आवश्यकमेव. सो तदर्थम् एव एतत् लिट्लकाररूपः पाणिनि महर्षि रचयाञ्चक्रिरे, निर्माणं स्थापितवन्तः. एतत् लिट्लकाररूपः कथम्? अहमेकम् उदाहरणं मुखेन अहं विस्तीर्णं करोमि, स्पष्टीकरोमि. वाल्मीकि ऋषिः रामायणं रचयाञ्चकार. एकवचनं, लिट्लकाररूपं, प्रथमपुरुषं. किमर्थं चकार इति चेत्, प्राचीनकाले 5,000 वर्षपूर्वं, प्राचीनकाले, एतत् कालसमये, कालघटनासमये अस्माकं शरीरं न विद्यन्ते खलु. एतत् 5,000 वर्षाणि पूर्वकं, तत्कालसमये अस्माकं शरीरं न विद्यन्ते. वयं जानीमः.
तो अस्माकं जीवनस्य कालसमय प्राक् एव बहूनि दूरं 5,000 वा 1,000 वा 50 वा 500 वा 100 वा अपि अस्माकं शरीरं तत् कालघट्टे न विद्यन्ते अविवेदी कारणं तत्कालसमयं कथम् अस्माभिः उल्लेखनं वा निर्दिष्टं वा करणीय एतत् लिट्लकाररूपेण पाणिनिमहर्षिः रामायणं रचयाञ्चकार इति सामान्यरीत्या इम्पर्फेक्ट अथवा परफेक्ट पास्ट टेन्स उत्तम भूतकालं वा अथवा अपूर्ण भूतकालं वा उत्तम भूतकालम् इति चेत् पाणिनि महर्षिः अररचम् इति he wrote इति अहम् अररचम् इति अहम् अररचम् I wrote कालं 5,000 वर्षात् पूर्वम् अहम् अरचयम् I was writing इति अहं लिखन् आसम् एतत् सामान्यरीत्या अस्माकं कालघट्टे विद्यमानाः एतत् घटना एव अस्माकं समये प्राचीनकालसमये लिट्लकाररूपम् एव वक्तव्यं परन्तु पश्यतु अत्र तत्त्वज्ञानम् उत्तमपुरुषरीत्या अहं चकार कथं भवति कारणं मम शरीरं साक्षात् 1,000 वर्षात् पूर्वं न विद्यते न अविवेद कथम् इदानीन्तनवेलायाम् उत्तमपुरुषरूपमुखेन अहम् एकं कार्यं चकार इति वक्तुं शक्यते अहम् एकं कार्यम् अकरवम् अथवा अकार्षम् उत्तमभूतकालम् अपूर्णभूतकालम् अहम् अकरवम् अकरवम् I was doing अहम् अकार्षम् I did शुद्धम् अहं चकार इति पाणिनि महर्षिः उत्तम पुरुष रीत्या उत्तम मध्यम प्रथम उत्तम पुरुष रीत्या पाणिनि महर्षि संस्कृत व्याकरणेषु किं कथम् एतादृश रूपाणि रचयाञ्चक्रिरे ते इति चेत् तत्कालसमये महर्षयः ते जानन्ति कथं जानन्ति तेषां पूर्वकालं कथम् अभवत् इति तेषां स्वेषां पूर्ण प्राचीनकालघट्टानि कथम् अभवत् इति तेषां ज्ञानदृष्टिमुखेन दैविकशक्तिमुखेन ते सर्वे अपि जानन्ति तदर्थम् एव ते एतादृश उत्तमपुरुषरीत्या अहं चकार अहं ददर्श I saw अहम् अपश्यम् अहम् अदर्शम् सामान्यरीत्या उत्तम भूतकालं वा अथवा अहम् अदर्शम् उत्तम भूतकालम् अहम् अपश्यम् इम्पर्फेक्ट अपूर्ण भूतकालं विषये वयं वदामः अहं ददर्श इति चेत् मम शरीरं साक्षात् रूपेण भौतिकरूपेण अथवा शारीरिकरूपेण न अस्ति परन्तु कथं वक्तुं शक्यते अहं ददर्श अहम् उवाद अहम् अवदं वा अथवा अहम् अवादिशं वा इति उत्तमं सामान्यरीत्या उत्तमभूतकालं वा अथवा अपूर्णभूतकालविषये वा परफेक्ट और इम्पर्फेक्ट पास्ट विषये अहम् उवाद तस्य अर्थः कः पूर्वकाल अतः एव अहं वदामि
पूर्वकाल समये प्राचीनकाल समये अस्माकं ऋषयः वा अस्माकं मुनिना वा ते सर्वे अपि जानन्ति तेषां पूर्वजन्मं वा पूर्वमरणं वा पूर्व जीवनस्य घटना वा सर्वमपि ते जानन्ति अतः एव मम पूर्वजन्मे अहं तादृशमेव कृतवान् इति सम्भाषणं कर्तुं पाणिनि महर्षिः उत्तमपुरुषं मध्यपुरुषं रीत्या वा लिट्लकाररूपं सः रचयाञ्चक्रिरे स्थापितवन्तः ते आवश्यकं नास्ति नो चेत् महाभारते अपि परन्दामदमनः महर्षि उक्तवान् उवाद मम पूर्वजन्मे अहम् एकं हरिणी रीत्या अहम् अटितवान् इति I was roaming like a deer in मम पूर्वजन्मे सामान्यरीत्या साधारण सम्भाषणेषु ऋषिणा मध्ये ते तादृशमेव उक्तवन्तः आसन् ते वदन्तः आसन् पूर्वजन्मनम् उल्लेखनं कृत्वा पूर्वजन्मविषयं सामान्य साधारण विषयमेव तेषां मध्ये इदानीं कश्चन पण्डिताः वदति स लिट्लकाररूपः कथं भवति चेत् साक्षात् रूपेण सः त्वं न तत्र तिष्ठति 2 वर्षपूर्वम् उदाहरणं दिल्ली महानगरे वा अमेरिका महानगरे एक प्रसङ्गम् आसीत् भवान् तत्र साक्षात् रूपेण तत्र न तिष्ठति अतिष्ठत् अत एव केचन स्थानेषु यदि भवान् न साक्षात् प्रत्यक्ष रूपेण न तिष्ठति तत् स्थाने एव लिट्लकार रूपं प्रयोक्तव्यं तदेव इति चेत् अहं वदामि एक प्रश्नं पृच्छामि किं प्रश्नम् इति चेत् कथम् अहं ददर्श मम साक्षात् रूपेण अहं वदामि साक्षात् रूपेण अहं शारीरिकरूपेण भौतिकरूपेण अहं तत्र स्थित्वा पृच्छामि अहं चकार अहं वदामि अहं चकार कथं भवति अहम् अकरवम् अथवा अहम् अकार्षं शुद्धमेव अहं चकार इति पूर्वकाले उल्लेखनं कृत्वा वक्तुम् आवश्यकं नास्ति मम शारीरमपि अहम् अत्रैव अस्ति अहं चकार ऐ डिड् मम साक्षात् रूपेण विना 2 वर्ष पूर्वमेव अन्य स्थानेषु भवान् न तिष्ठति न पश्यति तदर्थं तेषां मध्ये कश्चन सम्भवः घटिताः आसन् तत् उल्लेखनं कृत्वा एव तादृशं लिट्लकाररूपं प्रयोक्तव्यम् इति वक्तुं न साधु कारणम् अहं चकार मम साक्षात् रूपं तत्र अस्ति अत्र अस्ति अतः एव भगवान् वदति अहं मैटर कैनॉट बी क्रिएटेड और डिस्ट्रॉयड इति एंटोनियो वेलोसियस बौद्धशास्त्रमेव मैटर इति वस्तूनि नाशं कर्तुं न शक्यते उल्पादनं कर्तुमपि न शक्यते रूपस्य परिवर्तनमेव भवति रूपाणि परिवर्तनानि एव भवन्ति नाशनं वा अथवा नव उल्पादनं वा कर्तुं न शक्यते ओ बिग बैंग समये विस्फोटः अभवत् तत्काल समये एव उत्पादनं सम्पूर्णरीत्या सर्वमपि अभवत् अनन्तरम् उत्पादनस्य विषयं किमपि नास्ति उत्पादनं कर्तुं न शक्यते नाशं कर्तुमपि न शक्यते रूपस्य परिवर्तनं चेंज इन फॉर्म मात्रमेव भवति इति अतः एव भगवान् वदति भगवद्गीतायां विभागं पंचम विभागे 4 विभागे पंचम वचने भगवान् वदति हे अर्जुन बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन तानि अहं वेद सर्वाणि न त्वं वेद परन्तप बहूनि मे जन्मानि खर्च हुआ था बहुनी लॉट्स ऑफ जन्मास आई हैव स्पेंट
बहूनि मे व्यथितानि स्पेंट, बहूनि व्यथितानि जन्मानि बर्थ तव ऑफ योर्स, युष्मत् शब्द है षष्ठी विभक्ति एकवचन, तव ऑफ योर्स, तव च अर्जुन, ऑफ योर्स आल्सो अर्जुन, तानि दोस अहम वेद नो सर्वाणि, आई नो ऑल, न त्वं वेथ, त्वं वेथ, वेथ परन्तप, इज तपस्वी, अर्जुन इज तपस्वी, सर्वे जानन्ति, त्वं न जानाति इति भगवान स्पष्टतया सूक्ष्मतया विवरेण भगवान वदति, भगवान उवाच इति। अतः लिट्लकार रूप, अहं किं वदामि चेत् लिट्लकार रूपः ए बौद्ध शास्त्रेषु संबद्धः अस्ति। बौद्ध शास्त्रम् इति चेत् मैटर कैनॉट बी डिस्ट्रॉयड, मरणं नास्ति, जननं नास्ति, न अस्ति, परन्तु अस्माकं ऋषयः तेषां कालसमये ते सर्वे अपि जानन्ति तेषां तेषां स्वेषां स्वेषां पूर्वजन्म कथम् अभवत् इति। अतः सामान्यरीत्या तेषां कृते तेषां मध्ये उक्तवन्तः आसन्, अहं मम पूर्वजन्मे चकार तत् चकार इति। सामान्यरीत्या वयं वदामः खलु, अहं ह्यः अहम एक कार्यम अहम अकरवम अथवा अहम अकार्षम इति अहम सामान्य रीत्या आई वाज डूइंग, यदि अहम अकरवम सह तत्र समये आगच्छति इति इम्पर्फेक्ट एंड परफेक्ट पास्ट टेंस वयं प्रयुज्य वयं आंग्ल भाषायां वा तमिल भाषा हिंदी भाषायां वा सर्वेषां भाषाणां नियमः तादृशमेव भूतकाल विषये तावत् पर्यन्तमेव सन्ति। अस्माकं द्वे रूपमेव स्तः भूतकाल विषये, बट संस्कृत भाषायां विशेषतः तृतीयः रूपः लकारः अस्ति, तस्य नाम है लिट् लकारः इति। अतः एतत् सामान्य विषयः नास्ति, एतत् सर्वमपि विज्ञानविषयम् एव। अतः एव पाणिनि महर्षि एतादृश लिट् लकार रूपः प्रकटितवान्, रचितवान् इति। धन्यवादः, पुनर्मिलामः। तावत् पर्यन्तं भूयात् तावत् शुभमङ्गलं। हरि ओम्।